तत्राष्टदिक्षु परितो ब्रह्म्यादीनां च मण्डलम् तत्राष्टदिक्षु परितो ब्रह्म्यादीनां च मण्डलम् निजैर्गणैः परिवृतं भ्राजते नृपसत्तम निजैर्गणैः परिवृतं भ्राजते नृपसत्तम प्रतिब्रह्माण्डमातॄणां ताः समष्टय ईरिताः प्रतिब्रह्माण्डमातॄणां ताः समष्टय ईरिताः ब्राह्मी माहेश्वरी चैव कौमारी वैष्णवी तथा ब्राह्मी माहेश्वरी चैव कौमारी वैष्णवी तथा वाराही च तथेन्द्राणी चामुण्डाः सप्तमातरः वाराही च तथेन्द्राणी चामुण्डाः सप्तमातरः अष्टमी तु महालक्ष्मीर्नाम्नां प्रोक्तास्तु मातरः अष्टमी तु महालक्ष्मीर्नाम्नां प्रोक्तास्तु मातरः ब्रह्मरुद्रादिदेवानां समाकारास्तु ताः स्मृताः ब्रह्मरुद्रादिदेवानां समाकारास्तु ताः स्मृताः जगत्कल्याणकारिण्यः स्वस्वसेना समावृताः जगत्कल्याणकारिण्यः स्वस्वसेना समावृताः तत्सालस्य चतुर्द्वार्षु वाहनानि महेशितुः तत्सालस्य चतुर्द्वार्षु वाहनानि महेशितुः सज्जानि नृपते सन्ति सालङ्काराणि नित्यशः सज्जानि नृपते सन्ति सालङ्काराणि नित्यशः